हरि ओम मा ओम सहस्रशीर्षा पुरुषः सहस्राक्ष सहस्रपात शभोमिगुं सर्वत्र स्मृत्वात्यतिष्ठदशाङ्गुलं पुरुष एवेतगुं सर्वं जदभूतं यच्च भाव्यं उतामृतत्वशेषान् यदन्नेनातिरोहति एतावानस्य महिमातो जायाञ्च पुरुषः पादोश्च विश्वाभूतानि त्रिपादस्यामृतं त्रिवि त्रिपादूर्ध्व उदित पुरुषः पादोषेह भवत् पुनः ततो विख्वं विक्रामत ससनानः न सनि अभिः ततो विराट जायत विराजो अधिपुरुषः सजातो अतिरिषत् पश्चात् भूमि मतो पुरः तस्मात् ज्ञाः सर्वभूतः संभृतं प्रिकधाज्यं पशु इताञ्चक्रे वायव्यानारण्य ग्राम्याञ्च जी तस्मात् ज्ञाः सर्वभूतरिचः सामानि जगनिरे छन्दा गुंसि जगनिरे तस्मात्